भवते शतमिति वर्तयन्ते शतमेनमेव शतात्मानं भवते शतमनिमितं भवते शतमैश्वर्यं भवते शतमिति शतं देवायोः समानं भवते शताय पुरुषेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते श्री विघ्नेश्वर स्वामी संपूर्णः कृपाकटाक्षबलसिद्धिरस्तु सुब्रह्मण्येश्वर महास्वामी संपूर्णः कृपाकटाक्षबलसिद्धिरस्तु अय्यप्प स्वामी संपूर्णः कृपाकटाक्षबलसिद्धिरस्तु इष्टदेवता ग्रामदेवता आदित्यादेवता देवता संपूर्णः कृपाकटाक्षबलसिद्धिरस्तु समेत वीरभद्रेश्वर महास्वामी संपूर्णः कृपाकटाक्षबलसिद्धिरस्तु महास्वामी संपूर्णः कृपाकटाक्षबलसिद्धिरस्तु सीतारामलक्ष्मणाञ्जनेय स्वामी संपूर्णः कृपाकटाक्षबलसिद्धिरस्तु वेद ब्राह्मण वेदान्तरयोग्यफलसिद्धिरस्तु श्रीविदङ्गमदेवता संपूर्णः कृपाकटाक्षबलसिद्धिरस्तु विश्वेश्वर महास्वामी संपूर्णः कृपाकटाक्षबलसिद्धिरस्तु स्वामी रामलिंगेश्वर स्वामी स्फटिकलिंगेश्वर स्वामी श्री ललिता परमेश्वर देवी जगज्जननी कात्यायनी अम्बा परमेश्वर देवी संपूर्णः कृपाकटाक्षबलसिद्धिरस्तु शताय पुरुषेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते लोकाः समस्ताः सर्वे जनाः विराभवन्तु सर्वं सम्मङ्गलानि भवन्तु ओम स्वस्तिः చెప్పండి ఓం స్వస్తిః ఓం స్వస్తిః ఓం స్వస్తిః ఇది శివార్పణమస్తు ఓం శ్రీ పరమేశ్వర